ॐ चत्वारशृङ्गात्रयो अस्य पादाद्वे शीरुषे सप्तहस्तासोऽस्य त्रिधा बद्धो ऋषभोरोरवीति महो देवो मर्त्यागुम् आविवेश सप्तहस्तस्य शृङ्गः सप्तजिह्वो ऋषिरजकः त्रिपात् प्रसन्नवदनः सुखासीनः शुचिस्मितः स्वाहान्तु दक्षिणे पार्श्वे देवीं वामे स्वधां तथा बिभ्रद्दक्षिणहस्तैस्तु शक्तिमन्नं सृजं श्रवं तोमरं वज्रं वामे कृतपात्रं तु धारयन् मेषारूढं जुदाबद्धं गौरवर्णं महोजसं दोमद्वयं लोहिताक्षं तुत्तार्चिः सर्वकामदम् आत्माभिमुखमासीनमेवं ध्यायेत् हुताशनम् ॐ एष हि देवः प्रतिशोऽनुसर्वाः पूर्वो हि जातः सौगर्भे अन्तः स विजायमानस्य दृश्यमानः प्रत्यन्मुखास्तिष्ठति विश्वतो मुखः हे प्रान्मुखाग्ने मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव यथोक्तह्यवयाः विर्गृहाण स्वोदकेन वायिना प्रदक्षिणमग्निं प्रतमोह्य अग्निमलङ्कृत्य ओम अग्नये नमः हुतमहाय नमः हुताशने नमः कृष्णोत्ने नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः जातवेदसे नमो नमः ओम अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुव ओम एकं द्वे त्रीणि चत्वारि